प्रिय भक्तगण, 22वें सर्ग से आगे अब यहाँ 23वें सर्ग से शुरू होता है और जिसे आप ध्यान से क्रमशः थोड़ा थोड़ा करके संपूर्ण सुंदरकांड का पाठ सुनेंगे, जो बड़ा ही सुलभ और भक्तिपूर्ण भाव लेते हुए आनंददायक और प्रभावपूर्ण होगा। त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरं गते। राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीते न बहुमन्यसे। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत्। आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम्। प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः। मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः। नाम्ना सविश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयने कोपान् मार्जारसदृशेक्षणा। येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता। भर्त्सयन्ती तदा घोरमिदं वचनमब्रवीत्। वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेषु निवर्तिनः। बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः। सर्वासां च महाभागां त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम्। अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृद्देवता युद्धे नागगन्धर्वदानवाः। निर्जिताः समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वन्नेच्छसे धमे।
ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति स्मायतापाङ्गे किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै भयात् शैलाश्च शुभ्रुपानीयं जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनी। किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि। साधु ते तत्त्वतो देवी कथितं साधु भामिनी। गृहाण सुस्मिते वाक्यमन्यथा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे त्रयोविंशः सर्गः। चतुर्विंशः सर्गः। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषानार्य ऊचुस्तां वाक्यमप्रियम्। किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हषयनूपेते न वासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहारमनोरामान्न त्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसंगम्य विहरस्व यथा सुखम्। मानुषी मानुषं तन्तु राममिच्छसि शोभने राज्याद्भ्रष्टमसिद्धार्थं विक्लबं त्वमनिन्दिते। राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्यामिदं वचनमब्रवीत्। यदिदं लोकविद्विष्टमुदाहारथसङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादत मां सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः। तन्नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समुपतिष्ठति। अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथागस्त्यं सुकन्याच्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासम्मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमीपतिमनुव्रता। तथाहमिक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षस्यः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैर्वाक्यैरावणचोदिताः। अवलीनः स निर्वाक्यो
हनुमान् शिंशुपाद्रुमे सीतान् सन्तर्जयन्तीस्ता राक्षसीरशृणोत्कपिः तामभिक्रम्य संक्रुद्धा वेपमानान् समन्ततः भृशंसन्लिलिहुर्दीप्तान् प्रलम्बान् दशनच्छदान् ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान् नेयमर्हति भर्तारं रावणं राक्षसाधिपम् सा भर्त्स्यमाना भीमाभि राक्षसीभिर्वरानना सबाष्पमपसर्पन्ती शिंशुपां तामुपागमत् ततस्तां शिंशुपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरधारिणीं भर्त्सयाञ्चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्णतोदरी सीते पर्याप्तमेतावद्भर्तुः स्नेहो निदर्शितः सर्वात्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममापि तु वचः पथ्यं ब्रुवन्त्याः कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव अग्नेः स्वाहा यथा देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वन्न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली न च नः कुरुषे वाक्यं हितं कालपुरस्कृतम् आनीतासि समुद्रस्य पारमन्यैर्दुरासदम् रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धामस्माभिस्तु सुरक्षिताम् न त्वां शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुप्रपातेन त्यज शोकमनर्थकम् भज प्रीतिं च हर्षं च त्यजैतान् नित्यदैन्यताम्
सीते राक्षसराजेन सह क्रीडयथा सुखम् जानासि हि यथा भीरो स्त्रीणां यौवनमध्रुवम् यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे स्त्रीसहस्राणि ते सप्त वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्छूलमिदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां रावणेन हृतां दृष्ट्वा दौहृदो मे महानभूत् यकृत्प्लीहमथोत्पीडं हृदयं च सबन्धनम् आन्त्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रघसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्या नृशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सामृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्येमां ततः सर्वाः समान् कुरुत पिण्डकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमास्वाद्य नृत्यामोथ निकुम्भिलाम् एवं सम्भर्त्स्यमाना सा सीता सुरसुतोपमा राक्षसीभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे चतुर्विंशः सर्गः पञ्चविंशः सर्गः अथ तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनामसौम्यानां रुरोधजनकात्मजा एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता भाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः सा राक्षसी मध्यगता सीता सुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन च तर्जिता वेपते स्माधिकं सीता विशन्तीवाङ्गमात्मनः
वने यूथपरिभ्रष्टा मृगीकोकैरिवार्दिता सात्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनां भयत्रस्ता विवर्णवदनाभवत् तस्याः सा दीर्घविपुला वेपन्त्यासीतया तदा ददृशे कम्पिनी वेणी व्यालीव परिसर्पति सा निःश्वसन्ती दुःखार्ता शोकोपहतचेतना आर्ता व्यसृजदश्रूणि मैथिली विललाप च हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वश्रु मम कौसल्ये हा सुमित्रेति भामिनी लोकप्रवादः सत्योऽयं पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यदाहमेवं क्रूराभिः राक्षसीभिरिहार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता भर्तारन्तमपश्यन्ती राक्षसी वशमागता सीदामि खलु शोकेन कूलन्तो यहतं यथा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्याः पश्यन्ति मे नाथं कृतज्ञं प्रियवादिनं सर्वथा तेन हीनाय रामेण विदितात्मना तीक्ष्णं विषमिवास्वाद्य दुर्लभं मम जीवितं कीदृशं तु महापापं मया जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं सुदारुणं जीवितं त्यक्तुमिच्छामि शोकेन महतावृता राक्षसीभिश्च रक्षन्त्या रामो नासाद्यते मया धिगस्तु खलु मानुष्यं धिगस्तु परवश्यताम् न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे पञ्चविंशः सर्गः षड्विंशः सर्गः प्रसक्ताश्रुमुखी त्वेवं ब्रुवन्ती जनकात्मजा अधोगतमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ती महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमथ्याहमानीता क्रोशति बलात् राक्षसी वशमापन्ना
भर्त्स्यमानासु दारुणं चिन्तयन्ति सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अश्मसारमिदन्नूनमथवाप्यजरामरम् हृदयं मम येनेदं न दुःखेनावशीर्यते धिङ्मामनार्यामसतीं याहन्तेन विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरान्ताय वसुधायाः प्रियं वदम् भिद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहम् न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता चरणेनापि सव्येन न स्पृशेयन्निशाचरम् रावणं किं पुनरहं कामयेयं विगर्हितम् प्रत्याख्यातन्न जानाति नात्मानन्नात्मनः कुलम् यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति छिन्ना भिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता रावणन्नोपतिष्ठेयं किं प्रलापेन वश्चिरम् ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंक्षयात् राक्षसानां सहस्राणि जनस्थाने चतुर्दश येनैकेन निरस्तानि समां किन्नाभिपद्यते निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समां किन्नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किन्नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतां भार्यामिष्टान्नाभ्यवपद्यते इह स्थां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी धर्षणं मर्शयिष्यति हृतेति योऽधिगत्वा मां राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथाभ्यवपद्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयाद्वर्तमानान् स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम् विधमेच्छ पुरीं लङ्कां शोषयेच्च महोदधिम् रावणस्य च नीचस्य कीर्तिन्नाम च नाशयेत् ततो निहतनाथानां
राक्षसीनां गृहे गृहे यथाहमेवं रुदति तथा भूयो न संशयः अन्विष्य रक्षसान् लङ्कां कुर्याद्रामः स लक्ष्मणः न हि ताभ्यां नृपुर्दृष्टो मुहूर्तमपि जीवति चिता धूमाकुलपथा गृध्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथम् दुष्प्रस्थानोऽयमाख्याति सर्वेषां वो विपर्ययम् यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधमे शोषं यास्यति दुर्धर्षा प्रमदा विधवा यथा पुण्योत्सवसमृद्धा च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिम् सान्धकारा हतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निदग्धा रामसायकैः यदि नाम सशूरो मां रामो रक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनाधमेन मे समयो यस्तु निर्दिष्टस्तस्य कालोऽयमागतः स च मे विहितो मृत्युरस्मिन् दुष्टे न वर्तते अकार्यं ये न जानन्ति नैरृताः पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतम् नैते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनमपश्यन्ती सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना नाजानाज्जीवतीन् रामः समान् लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणम् नूनं ममैव शोकेन सवीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथं रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेर्भार्यया परमात्मनः दृश्यमानो भवेत् प्रीतिः सौहृदन्नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति
किन्नु मे न गुणाः केचित् किं वा भाग्यक्षयो मम याहं सीदामि रामेण हीना मुख्येन भामिनी श्रेयो मे जीवितान्मर्तुं विहीनाय महात्मनः रामादक्लिष्टचारित्राच्छूराच्छत्रुनिबर्हणात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तते धन्याः खलु महात्मानो मुनयस्त्यक्तकिल्बिषाः जितात्मनो महाभागा येषान्नस्तः प्रिया प्रिये प्रियान्न सम्भवेद् दुःखमप्रियादधिकं भयम् ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्त्वा प्रियेणैव रामेण विदितात्मना प्राणास्त्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षड्विंशः सर्गः सप्तविंशः सर्गः इत्युक्ता सीतया घोरं राक्षस्यः क्रोधमूर्छिताः काश्चिज्जग्मुस्तदाख्यातुं रावणस्य तरस्विनः ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थमनर्थार्थमथाब्रुवन् अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम् सीतान्ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितान् तदा राक्षसी त्रिजटावृद्धा शयानावाक्यमब्रवीत् आत्मानं खादतानार्या न सीतां भक्षयिष्यथ जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च एवमुक्तास्त्रिजटया राक्षस्यः क्रोधमूर्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटान्तामिदं वचः कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतम् उवाच वचनं काले त्रिजटा स्वप्नसंश्रितम् गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं
श्वेतं पर्वतमास्थिता रामेण सङ्गता सीता भास्करेण प्रभा यथा राघवश्च मया दृष्टश्चतुर्दंष्ट्रं महागजम् आरूढः शैलसङ्काशं चचार सह लक्ष्मणः ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्थस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जति ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयम् इहोपयातः काकुत्स्थः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरान् दिशमालोक्य जगाम पुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणः पतितो भुवि कृष्यमाणस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्चिरा भूमौ गर्दभाद्भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरन्नरकोपमम् मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदारक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशन् यां यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्तैलसमुक्षिताः वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयाता दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः
शङ्खदुन्दुभिनिर्घोषैर्नृत्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनम् चतुर्दन्तं गजं दिव्यमास्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैहायसमुपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्काचेयं पुरी रम्या सवाजिरथकुञ्जराः सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां सर्वा राक्षसयोषितः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तन्निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छत नश्यध्वं सीतामाप्नोति राघवः घातयेत् परमामर्षि युष्मान् सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनुव्रतां भर्त्सितां तर्जितां वापि नानुमन्स्यति राघवः तदलङ्क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचामवैदेहीमेतद्धि मम रोचते यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वं राक्षस्यः किं विवक्षया राघवाद्धिभयं घोरं राक्षसानामुपस्थितम् प्रणिपातप्रसन्ना हि मैथिलीजनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हामि मां देवीं वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्यामहत्प्रियम् दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईषच्छहृषितो वास्या दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतं वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः इत्यार्षे
श्रीमद् रामायणे सुन्दरकाण्डे सप्तविंशः सर्गः अष्टाविंशः सर्गः सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्या प्रियमप्रियार्ता सीता वितत्रास यथा वनान्ते सिंहाभिपन्ना गजराजकन्या सा राक्षसी मध्यगता च भीरुर्वाग्भिर्भृशन् रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता सत्यं बतेदं प्रवदन्ति लोके नाकालमृत्युर्भवतीति सन्तः यत्राहमेवं परिभर्त्स्यमाना जीवामि दीनाक्षणमप्यपुण्या सुखाद्विहीनं बहुदुःखपूर्णमिदं तु नूनं हृदयं स्थिरं मे विशीर्यते यन्न सहस्रधाद्य वज्राहतं शृङ्गमिवाचलस्य नैवास्ति दोषो मम नूनमत्र वध्याहमस्या प्रियदर्शनस्य भावन्न चास्याहमनुप्रदातुमलं द्विजो मन्त्रमिवाद्विजाय नूनं ममाङ्गान्यचिरादनार्यः शस्त्रैश्चितैश्छेत्स्यति राक्षसेन्द्रः तस्मिन्ननागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकृन्तः दुःखं बतेदं मम दुःखिताया मासौ चिरायाधिगमिष्यतो द्वौ बद्धस्य वध्यस्य तथा निशान्ते राजापराधादिव तस्करस्य हा राम हा लक्ष्मण हा सुमित्रे हा राम मातः सह मे जनन्या एषा विपद्याम्यहमल्पभाग्या महार्णवेनौरिव मूढवाता तरस्विनौ धारयतां मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ नूनं विशस्तौ मम कारणात्तौ सिंहर्षभौद्वा विववैद्युतेन नूनं स कालो मृगरूपधारी मामल्पभाग्यान् लुलुभे तदानीम् यत्रार्यपुत्रं विससर्जमूढा रामानुजं लक्ष्मणपूर्वजं च हा राम सत्यव्रत दीर्घबाहो हा पूर्णचन्द्रप्रतिमानवक्त्र हा जीवलोकस्य हितः प्रियश्च वध्यान्न मां वेत्सि हि राक्षसानाम् अनन्यदैवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे पतिव्रतात्वं विफलं ममेदं कृतं कृतघ्नेष्विव मानुषाणाम् मोघो हि धर्मश्चरितो मयायं तथैकपत्नीत्वमिदं निरर्थम् या त्वान्न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा पितुर्निर्देशं नियमेन कृत्वा वनान्निवृत्तश्चरितव्रतश्च स्त्रीभिस्तु मन्ये विपुले क्षणाभिस्त्वं रंस्यसे वीतभयः कृतार्थः अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा मोघं चरित्वाथ तपोव्रतं च त्यक्ष्यामि धिग्जीवितमल्पभाग्याम्
सा जीवितं क्षिप्रमहन्त्यजेयं विषेण शस्त्रेण शितेन वापि विषस्य दाता न हि मेऽस्ति कश्चिच्छस्त्रस्य वा वेश्मनि राक्षसस्य इतीव देवी बहुधा विलप्य सर्वात्मना राममनुस्मरन्ति प्रवेपमाना परिशुष्कवक्त्रा नगोत्तमं पुष्पितमाससाद सा शोकतप्ता बहुधा विचिन्त्य सीताथ वेण्युद्ग्रथनं गृहीत्वा उद्बुद्ध्य वेण्युद्ग्रथनेन शीघ्रम् अहं गमिष्यामि यमस्य मूलम् उपस्थिता सा मृदु सर्वगात्री शाखां गृहीत्वाथ नगस्य तस्यास्तु रामं प्रविचिन्तयन्त्या रामानुजं स्वं च कुलं शुभाङ्ग्याः शोकानिमित्तानि तथा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूवुः पुरापि सिद्धान्युपलक्षितानि इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 28 सर्गः 29 सर्गः तथागतान्तां व्यथितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रियाजुष्टमिवोपजीविनः तस्याः शुभं वाममरालपक्ष्म राजीवृतं कृष्णविशालशुक्लं प्रास्पन्दतैकन्नयनं सुकेश्या मीनाहतं पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः परार्थ्यकालागरुचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनस्तयोर्द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुनरूरुरस्या रामं पुरस्तात् स्थितमाचचक्षे शुभं पुनर्हेमसमानवर्णमीषद्रजोध्वस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रदन्त्याः किञ्चित्परिस्रंसतचारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठं स्वक्षिभ्रुकेशान्तमरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रं राहुर्मुखाच्चन्द्र इव प्रमुक्तः सा वीतशोकाव्यपनीततन्द्री शान्तज्वरा हर्षविबुद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 29 सर्गः 30 सर्गः हनुमानपि विक्रान्तः सर्वं शुश्राव तत्त्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जनम् अवेक्षमाणस्तान् देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां
चिन्तयामास वानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षत गूढेन चरता तावदवेक्षितमिदं मया राक्षसानां विशेषश्च पुरी चेयमवेक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्याप्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयां येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखार्तां दुःखस्यान्तमगच्छतीम् यद्यप्यहमिमां देवीं शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमविन्दन्ति जानकी जीवितं त्यजेत् मया च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षमनर्हञ्चाभिभाषितम् कथन्नु खलु कर्तव्यमिदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितम् रामश्च यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रतिब्रूयामसम्भाष्य सुमध्यमाम् सीतासन्देशरहितं मामितस्त्वरया गतं निर्दहेदपि काकुत्स्थः क्रुद्धस्तीव्रेण चक्षुषा यदि चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनन्तस्य ससैन्यस्य भविष्यति अन्तरन्त्वहमासाद्य राक्षसीनामिह स्थितः शनैराश्वासयिष्यामि सन्तापबहुलामिमाम् अहं त्वतितनुश्चैव वानरश्च विशेषतः वाचञ्चोदाहरिष्यामि मानुषीमिह संस्कृताम् यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यथेयमनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासङ्गमिष्यति ततो जातपरित्रासा शब्दं कुर्यान्मनस्विनी जानमाना विशालाक्षी रावणं कामरूपिणं सीतया च कृते शब्दे सहसा राक्षसी गणाः नानाप्रहरणो घोरः समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वधे च ग्रहणे चैव कुर्युर्यत्नं यथा बलम् गृह्य शाखाः प्रशाखाश्च
स्कन्धांश्चोत्तमशाखिनाम् दृष्ट्वा विपरिधावन्तं भवेयुर्भयशङ्किताः मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृताननाः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने ते शूलशक्तिनिस्त्रिंश विविधायुधपाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्वेगकारणात् समृद्धस्तैस्तु परितो विधमन् रक्षसां बलं शक्नुयान्न तु सम्प्राप्तुं परं पारं महोदधेः मां वा गृह्णीयुराप्लुत्य बहवः शीघ्रकारिणः स्यादियञ्चागृहीतार्था मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंस्युरिमां वाजनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यं पश्यामि रामस्य साहाय्यं कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेत महोदधिं कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्चनिस्संशयं कार्यं कुर्यात् प्राज्ञः ससंशयम् प्राणत्यागश्च वैदेह्या भवेदनभिभाषणे एष दोषो महान् हि स्यान्मम सीताभिभाषणे भूताश्चार्था विनश्यन्ति देशकालविरोधिताः विक्लबन्धूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यन्न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान्नो द्विजेतवा इति सञ्चिन्त्य हनुमांश्चकारमतिमान् मतिम् राममक्लिष्टकर्माणं सुबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतमानसाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरम् श्रद्धास्यति यथा हीयं तथा सर्वं समादधे इति स बहुविधं महानुभावो जगति पतेः प्रमदामवेक्षमाणः मधुरमवितथं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनुमान् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 30 सर्गः।
एकत्रिंशः सर्गः। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रवे मधुरं वाक्यं वैदेह्याव्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन् महायशाः। राजर्षीणां गुणश्रेष्ठस्तपसाचर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले। अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः। पार्थिवव्यञ्जनैर्युक्तः पृथुश्रीः पार्थिवर्षभः। पृथिव्यां चतुरन्तायां विश्रुतः सुखदः सुखी। तस्य पुत्रः प्रियो ज्येष्ठस्ताराधिपनिभाननः। रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम्। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। रक्षिता जीवलोकस्य धर्मस्य च परन्तपः। तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनम्। तेन तत्र महारण्ये मृगयां परिधावता राक्षसानि हताः शूरा बहवः कामरूपिणः। जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ। ततस्त्वमर्षापहृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया। समार्गमाणस्तां देवीं रामः सीतामनिन्दिताम् आससाद वने मित्रं सुग्रीवन्नाम वानरम्। ततः सवालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत्कपिराज्यं तत्सुग्रीवाय महाबलः। सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः। अहं सम्पाति वचनाच्छतयोजनमायतम् अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः। यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अश्रौषन् राघवस्याहं सेयमासादिता मया। विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता। ततः सा वक्रकेशान्ता सुकेशीकेशसंवृतम् उन्नम्य वदनं भीरुः शिंशुपावृक्षमैक्षत। निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति। सातिर्यगूर्ध्वं च तथाप्यधस्तान् निरीक्षमाणा तमचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्थम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः।